मुदाकरात्ममोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नताशुभासुनाशकं नमामि तं विनायकं न ते तरातिभीकरं नवोदितार्कभास्वरं नमः सुरारिनिज्जरं न तात्विकापदुत्तरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरे धरोधरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरं नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं पुरारिगर्वशर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं भजे पुराणवारणं निदान्तगन्तिदन्तगन्तमन्तगन्तकत्मजम् अचिन्त्यरूपमन्दहीनमन्दराय कृण्डनं हृदन्तरे निरन्तरं दसन्तमेव योगिनः तमेकदन्तमेव तं चिन्तयामि सन्ततं महागणेशपञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् आरोगत अदोषितं सुसाहितीं सुपुत्रता समाहितायुरष्टभूतिमभ्युपैति सोचिर समाहितायुरष्टभूतिमभ्युपैति सोचिर।